श्रीसूर्यशतकं जम्भारातीभकुम्भोद्भवमिव दततः सान्द्रसिन्दूररेणुं रक्तासिक्तायुवौघैरुदयगिरितटी धातुधाराद्रवस्य आयान्त्यातुल्यकालं कमलवनरुचे वारुणावो विभूचै भूयासुर्भासयन्तो भुवनमभिनवा भानवो भानवीयाः भक्तिप्रह्वाय दातुं मुकुलपुटकुटीकोटरक्रोडलीनां लक्ष्मीमाकृष्टुकामा इव कमलवनोद्घाटनं कुर्वते कालाकारान्धकाराननपतितजगत्साध्वसध्वंसकल्याः कल्याणं वः क्रियासुः किसलयरुचयस्ते करा भास्करस्य गर्भेष्वम्भोरुहाणां शिखरिषु च चिताग्रेषु तुल्यं पतन्तः प्रारम्भे वासरस्यप्युपरति समये चैकरूपास्तथैव निष्पर्यायं प्रवृत्तास्त्रिभुवनभवनप्राङ्गणे प्रान्तयुष्मान् ऊष्माणं तन्तदाध्वस्रमजमिव भृशं बिभ्रतो भद्रपादाः भ्रभृश्चत्तुत्तरेशत्युसितमश्रुसमुद्वीक्ष्य वीतावृतीन् प्राङ् जन्तुस्तन्तोऽन्यथायानतनुवितनुते तिग्मरोचिर्मरीचीन्ते सान्द्रीभूय सज्जः क्रमविशददशाशादशाली विशालं सत्सम्पादयन्तोऽम्बरमलम् मङ्गलं बोधिसन्तो न्यकुर्वन्नौषधीशे मुषितरुचि शुचे औषधी प्रोषिताभा भास्वद्ग्रावोद्गतेन प्रथममिव कृताभ्युद्गतिः पावकेन पक्षक्षेदव्रणाश्रुप्सुत इव दृषदो दर्शयन् प्रातरद्रे आहताम्रस्तीव्रभानो अनभिमतग्धे स्ताद्गवस्तुद्गमो वः सेनघ्राणाङ्घ्रिपाणि व्रणिभिरपघनेर्गर्घना व्यक्तघोषान् दीर्घाघ्रातानघोहे पुनरपि घटयत्येकवुल्लाघयन्यः घर्मासोस्तस्य वोन्तद्विगुण घनघृणा निघ्न निर्विघ्नवृत्ते दत्तार्थाः सिद्धसङ्घैर्विदधतुगुणनयः शीघ्रमंहो विघातम् बिभ्राणा वामनत्रं प्रमथमथमथे प्रथममथ तथैवांशवः प्रांशवो वः क्रान्ताकाशान्तराळास्तदनु दश दिशः पोरयन्तस्ततोऽपि धान्तादाच्छिज्य देवद्विष इव बलिनो विश्वमास्विष्णुवानाः कृच्छाण्युच्छाळि हेलोपहसितहरयो हारिदस्वा हरन्तु उद्गाढेनारुणिम्ना विदधति बहुलं येरुणस्यारुणत्वम् मूर्धो धूतौ खलीनक्षतरुधिररुचो ये रथा स्व्याननेषु शैलानां शेखरत्वं श्रितशिखरिशिखास्तन्वते ये दिशन्तु प्रेङ्खन्तखेखरांसो खचितदिनमुखास्ते मयूखा सुखं वः तत्तानन्दाः प्रजानां समुचितसमया कृष्णसृष्टे पयोभिः पूर्वाह्णे विप्रगीना दिशि दिशि विरमच्चह्निसंहारभाजः दीप्तांसो दीर्घदुःखप्रभव भवभयोदन्वतुत्तारणावो गावो वः भावनानां परमपरिमितां प्रीतिमुत्पादयन्तु बन्धध्वं सैकहेतुं शिरसि नतिरसाबद्धसञ्झाञ्जलीनां लोकानां ये प्रबोधं विदधति विपुलां भोजषण्डाशयेव ते युष्माकं स्वचित्तप्रथितपृथुतरप्रार्थना कल्पवृक्षाः कल्पन्तां निर्विकल्पं दिनकरकिरणाः केतवः कल्मषस्य धारारायोधनायापदि सपदि करालम्बभूता प्रपाते पतिपुरप्रस्थितौ वीच एव निर्वाणो जोगियोगि प्रगमनिजतनुद्वारिवेत्रायमाणास्तायन्तां तीव्रभानो दिवस मुखसुखारश्मयः कल्मषाद्वः प्राचीप्रागाचर्यञ्चो नतिचिरमचले चारुचूडामणित्वं मुञ्चिन्त्यो रोचनाम्बुप्रचुरमिव दिशामुच्चके चर्चनाया चाटोत्कै चक्रनाम्नां चितुरमविचलैर्लोचनैरर्च्यमाना चेष्टन्तां चिन्तितानाम् उचितमचरमाश्चण्डरोचीरुचो वः एकं ज्योतिदृशौ द्वे त्रिजगति गदितान्यब्जजास्यै चतुर्भिः भूतानां पञ्चमं यान्यलमृतुषु
तथा षट्सु नानाविधानि युष्माकं तानि सप्तत्रिदश मुनिनुतान्यष्टदिग्भाजिभानो यान्ति प्राह्णेन वत्तं दश दधतु शिवं दीधितीनां च तानि आवृत्तिभ्रान्तविश्वाश्रमविदधतः शोषिणः स्वोष्मणेव ग्रीष्मेदावाग्नितप्ता युवरसमसकृत्ये धरित्र्या धयन्ति ते प्रावृष्यात्तपाना अतिशयरुज युवोध्वान्ततोया हिमर्तौ मार्ताण्डस्या प्रचण्डाश्चिरमशुभविदे भेषवो वो भवन्तु तन्मानादिग्वधूनं समधिकमधुरालोकरम्यामवस्थाम् आरूढप्रौढिलेशोत्कलितकपिलिमालङ्कृतिः केवलैव उज्जृम्भाम्भोजनेत्रद्युतिनिदिनमुखे किञ्चिदुद्भिज्यमाना स्मिश्रुश्रेणीव भासां दिशतु दशशती शर्मघर्मत्विषो वः मौळीन्दोर्मैषमोषे द्युतिमिति वृषभाङ्केन यः शङ्किनेव प्रत्यग्रोद्घाटिताम्भोरुहकुहरगुहा सुस्थितेनेव धात्रा कृष्णेनध्वान्तकृष्ण स्वतनुपरिभव त्रस्नेव स्तुतोलं त्राणायस्तत्तनीयानपितिमिररिपोः सत्विषामुद्गमो वः विस्तीर्णं व्योमदीर्घाः सपदि दश दिशो व्यस्तवेलाम्भसोऽब्दीन् कुर्वद्भिदृश्य नाना नगनगरनगा भोगपृथ्वीं च पृथ्वीं पद्भिन्युच्छास्य ते यैरुषसि जगदपि ध्वंसयित्वा मुस्राविस्रावयन्तु द्रुतमनभिमतं ते सहस्रत्विषो वः अस्तव्यस्तत्वशून्यो निजरुचिरनिशानश्वरः कर्तुमीशो विश्वं वेस्मेव दीपः प्रतिहततिमिरं यः प्रदेशस्थितोऽपि दिक्कालापेक्षयासौ त्रिभुवनमटतस्तिग्मभानोर्नवाख्यां यातः सतक्रतव्यां दिशि दिशतु शिवं सोर्चिषामुद्गमो वः मागान्नाळिं मृणाळी मृदिरिति दयये वा प्रविष्टो हि लोकालोकस्य पार्श्वं प्रतपति न परं यस्तदाख्यार्धमेव ऊर्ध्वं ब्रह्माण्डखण्डस्फुटन भयपरित्यक्तदैर्घ्योजुषीम्नि स्वेच्छावस्यावकाशावधिरवतु सवस्तापनो रोचिरोगः अस्यामः एको न भवति भुवनान्तोऽपि विदेन्धकारे सज्जः प्रालेयपादो न विलयमचलश्चन्द्रमा अप्युपैति बन्धः सिद्धाञ्जलीनां न हि कुमुदवनस्यापि यत्रोज्जिहाने तत्प्रातः प्रेक्षणीयं दिशतु दिनपदे धाम कामाधिकं वः यत्कान्तिं पङ्कजानां न हरति कुरुते प्रच्युधादिक्यरम्यां नोधत्ते तारकावां तिरयति नितरामासु यन्नित्यमेव कर्तुं नालं निमेषं दिवसमपि परं यत्तदेकं त्रिलोक्या चक्षुः सामान्य चक्षुर्विसदृशमभविद्भास्वतस्तान्महो वः क्ष्माक्षेपी यक्षवाम्बः शिशिरतरतलस्पर्शतर्षादृते वा द्रागासानेतुमासाद्विरदकरसरः पुष्कराणीव बोधम् प्रातः प्रोल्लङ्घ्य विष्णोः पदमपि कृपये वातिवेगाद्दवीय शुद्धामं ज्योतमाना दहतु दिनपते दुर्निमित्तं जुतेर्वः कल्पापाय वायोरदयदयदल क्ष्माधरस्यापि गम्या गाढोद्गीर्णोज्ज्वलश्रीरहनिररहिता नोतम प्राप्तोत्पत्तिः पतङ्गान्न पुनरुपगता मोषमुष्णत्विषो वर्तिः सैवान्यरूपा सुखयतु निखिलद्वीपदीपस्य दीप्तिः
निःशेषा सेवपूरप्रवरगुरुगुणश्लाघनीयस्वरूपा पर्याप्तं नोदयादो दिनगमसमयोऽप्युप्लवेऽप्युन्नतैव अत्यन्तं ज्ञानभिज्ञा क्षणमपि तमसा साकमेकत्र वस्तुं प्रज्ञस्येद्दारुचिर्वो रुचिरिवरुचिता स्याप्तये वस्तुनोऽस्तु बिभ्राणः शक्तिमासु प्रशमितबलवत्तारकौर्जित्य गुर्वीं कुर्वाणो लीलयातः शिखिनमपि लसच्चन्द्रकान्तावभासम् आदध्यादन्धकारे रतिमतिशयिनीम् आवहिन् वीक्षणानाम् भारो लक्ष्मीमपारामपर इव गुहो हर्पतेरातपोवः ज्योत्स्नां सकर्षपाण्डुज्युतितिमिरमशीशेषकल्माषमीश जृम्भोद्भूतेन पिङ्गं सरसिजरजसा सञ्चया सोणशोचिः प्रातः प्रारम्भकाले सकलमिव जगच्चित्रमुन्मीलयन्ती कान्तिस्तीक्ष्णत्रिशोक्ष्णां मुदमुपनयतात्तुलिके वातुलां वहाम् आयान्ति किं सुमेरोः सरणिररुणिता पाद्मरागैः परागैराहोस्वित्सस्यमाहारजन विरचितां वैजयन्ती रथस्य माञ्जिष्टे पृष्ठवाहा वणिविद्युतशिरश्चामराळीनुलोकैः आसङ्ख्यालोकितैवं सवितुरघनुदे स्तात्प्रभातप्रभावः ध्वान्तध्वंसं विधत्ते न तपतिरुचिमन्नातिरूपं व्यनक्ति न्यक्तं नीत्वापि नक्तं न वितरति तरां तावदह्नश्चिशं यः सप्रातर्मा विरंसीत सकलपटिमा पूरयन्युष्मदासामासाकाशावकाशावतरण तरुणप्रक्रमो अर्कप्रकाशः तीव्रं निर्वाणहेतुर्यदपि च विपुलं यत्प्रकर्षेण चाणु प्रत्यक्षं यत्परोक्षं यदिह यदपरं नश्वरं शाश्वतं च यत्सर्वस्य प्रसिद्धं जगति कतिपये योगिनो यद्विदन्ति ज्योतिस्तद्विप्रकारं सवितुरवतु वो बाह्यमाभ्यन्तरं च रत्नानां मण्डनाय प्रभवति नियतोद्देशलब्धावकाशं वह्नेर्दार्वादिदग्धुं निजजडिमतया कर्तुमानन्दमिन्दोः यत्तु त्रैलोक्यभूषा विधिरगदहनं ह्लादिवृष्ट्यासु तद्वो बाहुल्योत्पज्यकार्याधिकतरमवतारेकमेवार्कतेजः मेलच्चक्षुर्विजिह्मा श्रुतिजडरसनं निघ्नितघ्राणवृत्ते स्वव्यापाराक्षमत्व परिमुषीतमनः श्वासमात्रावशेषं विस्रस्ताङ्गं पतित्वा सपदपहरता तस्त्रियं वो अर्कजन्मा कालव्यालावलीढं जगदगद इवोत्थापयन् प्राक्प्रतापः निःशेषं नैषमम्भः प्रसभमपनुदन्नश्रुलेशानुकारी स्तोकस्तोकापनीत अरुणरुचिरचिरातस्तदोषानुषङ्गः दाता दृष्टिं प्रसन्नां त्रिभुवननयनस्यासु युष्मद्विरुद्धं वध्याद्भ्रद्नस्य सिद्धाञ्जनविधिरपरः प्राक्तनो अर्चिप्रचारः भूत्वा जम्भस्य भेत्तुः ककुभिपरिभवारम्भभो शुभ्रभानो बिभ्राणाभभ्रुभावं प्रसभमभिनवाम्भोजजुम्भा प्रगल्भा भूषा भूयिष्ठशोभा त्रिभुवनभवनस्यास्य वैभाकरीया विभ्रान्तिभ्राजमाना विभवतु विभवोद्भूतये सा विभावः संसक्तः सिक्तमूलादभिनवभुवनोज्जानकौतूहलिन्या यामिन्या कन्ययेवा अमृतकरकलशावर्जितेनामृतेन
अर्कालोकः क्रियाद्वो मुदमुदय शिरश्चक्रवाळालवालादुद्यद्बालप्रवाळप्रतिमरुचिरः प्रातपप्ररोहः भिन्नं भासारुणस्य क्वचिदभिनवया विद्रुमाणां त्रिषेवा तङ्गन्नक्षत्ररत्नद्युतिनिकरकराळान्तराळं क्वचिच्च नान्तर्निःशेषकृष्णश्रियमुदधिविव ध्वान्तराशिं पिबस्तादौरः पूर्वोऽप्यपूर्वो अग्निरिव भवदः पृष्टयैर्कावभासः गन्धर्वै गज्जपज्जव्यतिकरितवचो हृज्यमातोज्जवाज्यै राज्यैर्यो नारदाज्यैर्मुनिभिरभिनुतो वेदवेज्यैर्विभिज्या आसाद्यापज्यतेयं पुनरपि च जगद्यौवनं सद्य उद्यन्नुज्योतो ज्योतितज्जोज्यतु दिवसकृतो साववद्यानिवोज्जा आवानैश्चन्द्रकान्तैश्च्युततिमिरतया तारवात्तारकाणामेणाङ्कालोकपोपा लोपादुपहत त्वमसामोषधीनां लयेन आरादुत्प्रेक्ष्यमाणा क्षणमुदयतटां तर्हि तस्या हिमांसो राभाप्राभातकीवो वतु न तु नितरान्तावदाविर्भवन्ति सानोदयेनारुणितदळ पुनर्यौवनानां वनानां मालीढपूर्वा परिहृता कुहरोपान्तनिम्ना भावो भावोपशान्तिं दिशतु दिनपतेर्भासमाना समाना राजीवरेणो समसमयमुदेतेव यस्या वयस्या उज्जृम्भाम्भोरुहाणां प्रभवति पयसां याश्रियेणोष्णतायै पुष्णाच्चालोकमात्रं न तु दिशति दृशां दृश्यमाना विघातम् पूर्वाद्रेरेव पूर्वं दिवमनुच पुनः पावने दिग्मुखानामेनां शैनी विभासा नुदनुनतु पतैर्कास्पदं प्राक्तनीवः वाचां वाचस्पतेरप्यचलभिदुचिताचार्यकाणां प्रपञ्चैर्वैरिञ्चानां तथोच्चारित रुचिमदृचां चाननानां चतुर्णाम् उच्चेताच्चासुवाच्यश्च्युतिसुचिचरितं यस्य नोच्चैर्विवेच्चा प्राच्यं वर्चश्च चिरमुपचिनुता तस्य चण्डाचिशो वः मूर्धध्यद्धातुरागस्तरुषु किसलयो विद्रुमौघः समुद्रे दिग्मातं गोत्तमाङ्गेष्वभिनव निहितः सिन्दूररेणुः सीम्निं व्योमश्च हेम्नः सुरशिखरिभुवो जायते यः प्रकाशः सोऽनिम्नासौ करासो रुषसि दिशतु वः शर्मशोभैकदेशः अस्ताद्रीसोत्तमाङ्गे सितसे सिनितमः कालकूटे निपीते याते व्यक्तिं पुरस्तात् अरुणकिसलये प्रत्युषः पारिजाते उद्यन्त्या रक्तपीताम्बर विशदतरो दीक्षिता तीक्ष्णभानो लक्ष्मीरिवास्तु स्फुटकमलपुटोपाश्रया श्रेयसेवः नोदन्वाञ्जन्मभूमिर्न तदुदरभुवो बान्धवा कौस्तुभाजा पाणो पद्मं न यस्याः न च नरकरिपूरप्सली वासवे स्म तेजोरूपा परैव त्रिषु भुवनतलेष्वादधाना व्यवस्थां सा श्रीश्रेयांसि दिस्याद शिशिरमहसो मण्डलाग्रोद्गतावः रक्षन्तः क्षुण्णहेमोपलपटलमलं लाघवादुत्पतन्तः पातङ्गापङ्गवैज्ञाजितपवनजवावाजिनस्ते जगन्ति येषां वीतान्यचिह्नो नयमपि वहतां मार्गमाख्यातिमेरा उज्जुन्युद्दामदीप्तिज्जुमणिमणिशिला वेदिका जातवेदाः पृष्ठापुष्णेतरांसो
कृष्णापुष्टेन सुपातैरतिनिकटतया दत्तदाहातिरेकैरेकाः क्रान्तकृष्णत्रिदिवपदपृथुस्व्यासशोषाश्रमेण त्रिपुरोदन्यास्तरन्ता महितविहितये विहतये सप्तयः सप्तसप्तेरभ्यासाकाशगङ्गा जलसरलगलावाग्नताग्राननावः मत्वान्या पार्श्वतोऽस्वान् स्फटिमणिदृशदृष्ट देहा द्रवन्ति व्यस्ते हन्यस्तसञ्जयमिति मृदुपदा पद्मरागोपलेषु सादृश्यादृश्यमूर्तिर्मरकतकटके शिष्टसूता सुमेरो मूर्धन्यावृत्तिलब्धधृतगतिरवता बृध्नवाहावळेर्वः हेलालोलं वहन्ति वृषधररमनस्याग्रजेनाक्वकृष्टा सर्वाहिन्या सुदूरं जिनितजवजया स्यन्दनस्य देना निर्व्याजं तापमाने हरितरुचि निजस्फीतफेनाहितश्री रश्रेयं सस्रपङ्क्तिः शमयतु यमुने वापरातापनीवः मार्गोपान्ते सुमेरोर्नुवतिरुतिनतो नाकधाम्नां निकाये वीक्ष्य व्रीडावतीनां प्रतिकुहरमुखं किन्नरीणां मुखानि सूते सूयच्च पीषज्जडगतिवहतां कन्धराग्रैर्वलिद्भिः वाहानां यस्य तातः सममसमहरे हेषितं कल्मषाणि ध्वन्वन्तो नीरदाळि निजरुचिहरिताः पार्श्वयोः पक्षतुल्यास्तालुत्तानैः कलीनैः खचितमुखरुचश्चोतता लोहितेन उड्डीय व्रजन्तो वियतिजववशादर्कवाः क्रियासुः क्षेमं हेमादिहृज्यः द्रुमशिखरशिरश्रेणिशाखासुखावः प्रातः शैलाग्ररङ्गे रजनीयवनिकापाय संलक्ष्य लक्ष्मी विक्षिप्या पूर्वपुष्पाञ्जलिमुडुनिकरं सूत्रधारायमाणः यामेषुं केष्विवाह्नः कृतरुचिषु चतुर्ष्येव लब्धप्रतिष्ठामव्यत्रस्तावयन्वो जगदटनमहानाटिकां सूर्यसूतः आक्राञ्चावाह्यमानं पशुमिव हरिणा वाहकोऽग्र्यो हरीणां भ्राम्यन्तं पक्षपातात् जगति समरुचिः सर्वकर्मैकसाक्षी शत्रुं नेत्रश्रुतीनामवजयति वयो ज्येष्ठभावे समेऽपि स्त्रीणां धाम्नां निधिर्यः स भवदकनुदे नूतनस्तादनूरुः दत्तार्घे दूरनम्रे वियति विनयतो वीक्षितः सिद्धसाच्छै सानाच्छं सारधिर्वः स दशशतरुचे सातिरेकं करोतु आपीय प्रातरेव प्रततहिमपयस्यन्दिनीरिन्दुभानु यः काष्ठादीपनोऽग्रे जडित इव भृशं सेवते पृष्ठतोऽर्कं मुञ्चन्स्मिन्निनादो दिनगमसमये संहरश्च स्वतन्त्रा स्तोत्रप्रख्यातवीर्यो विरत हरिपदाक्रान्तिबद्धाभियोगः कालोत्कर्षालहुत्वं प्रसवमधिपतो योजयन्योदिजानां सेवाप्रीतेन पूष्णा स्वसम इव कृतस्त्रायतां सोरुणो वः स्यातः श्यामालताया परशुरिव तमोरण्यवह्नेरिवार्चिः प्राच्येवाग्रे ग्रहीतुं गृहकुमुदवनं प्रागुदस्तो गृहस्थः ऐक्यं भिन्दञ्जुमो जुभूम्योरवधि इव भुवितः देव विश्वप्रबोधं वाहानां वो विनेता व्यपनयतु विपन्नामधामाधिपस्य पौरस्त्यस्तो यदत्तो पवन इव पतत्पावकस्येव धूमो विश्वस्येवादिसर्गः प्रणव इव परं पावनो वेदरासे सञ्झानृत्योत्सवेच्छोरिव मदन रिपो नन्दिनान्दिनिनादः सौर्यस्याग्रे सुखं वो वितरतु विनतानन्दनस्यन्दनस्य पर्याप्तं तप्तचामी करकटकतटे क्लिष्टशीतेतरां सा वासीदस्यन्दनास्यानुकृतिमरकते पद्मरागायमाणः
यः स्वोत्कर्षां विभूषां कुरुत इव कुलक्ष्माभृति सस्यमेरो रेणांस्यह्नाय दूरं गमयतु स गुरुः काद्रवेयद्विषो वः नीत्वा स्वान् सप्तकक्षा इव नियमवशं वेत्रकल्पप्रतोदास्तूर्णं धान्तस्य रासा वितरजनदिवोत्सारिते दूरभाजी पूर्वं पृष्णो रथस्य क्षितिपुरधिपतीन् दर्शयन्स्त्रायतां वस्त्रैलोक्यास्थानदानोज्जत दिवसपते प्राक्प्रतिहारपालः वज्रिञ्जातं विकासी क्षणकमलवनं भासिना भासि वह्ने तातं नत्वास्य पार्श्वान्नययमहिषं राक्षसा वीक्षितास्तसप्तीन् सिञ्च प्रचेतः पवनभजजवं वित्तपावेदितस्त्वं वन्दे सर्वेति जल्पप्रतिदिश मदिपान् पातु पूष्णोर्गणीर्वः पाशानासन्तपालादरुणवरुणतो माग्रहिः प्रग्रहार्थं तृष्णां कृष्णस्य चक्रे जिहिः नहि रथो याति मे नैकचक्रः योक्तुं युज्यन् किमुच्चैस्रव सम अभिलष अष्टमं वृत्रक्षेत्रोस्त्यक्त्यान्यापेक्ष विश्वोपकृतिरिति रविः शास्ति यं सोवताद्वः नोमूर्च्छाच्छिन्नवां च श्रमविवशवपुर्नैव नाप्यास्य सोषी पान्धपज्झेतराणि क्षपयतु भवतां भासुतोऽग्रेसरः सः यः संसृज्य त्रिलोकी मटति पटुतरैस्तप्यमानो मयूखैराराधारामरेखामिव हरितमणिश्यामलाम् अस्य पङ्क्तिं सीदन्तोऽन्तर्निमज्जडखुरमुसला सैकतेनाकनद्याः स्कन्दन्तः कन्दराळी कनकशिखरिणो मेखलासु स्खलन्तः दूरं दूर्वास्थलोत्का मरकत तृषदिस्थास्नवो यन्नयाताः पूष्णोऽस्वापूरयन्यस्तदवतु मुजवने हुङ्कृते नाग्रगो वः पीनोरः प्रेरिताभ्रैश्चरमुखरपुटाग्रस्थिते प्रातरद्रा दीर्घाङ्गैरदस्तो हरिभिरपगता सङ्ग निःशब्दचक्रः उत्तानानोरुमूर्धा वनति हठभवत् द्विप्रतीपप्रणामः प्राह्णे श्रेयो विदत्तां सवितुरवतरान्योमवीथिं विरधो वः ध्वान्तो गध्वंसदीक्षा विधिगुरुवहता प्राक्सहस्रं कराणामर्यम्णायोगरीयः पदमतुलमुपानीयताध्यासनेन सहस्रान्तानां नितान्तां भरमिव मरुतामक्षमाणां विसोढुं स्कन्दं व्रजन्मो वृजिनविहतये भास्वतः स्यन्दनोऽस्तु योक्त्रीभूतान् रथस्य ग्रसितुमिव पुरोधन्दसूकान् दधानो वेधाव्यस्ताम्बुवाः वलिविहितभृत्पक्षविक्षेपसोभः सावित्रः स्यन्दनोऽसो वनिरतिशयगनिप्रीणितानूरुरेणः क्षेपीयो वो गरुत्मान् इव हरतु हरिच्छा विधेयप्रचारः एकाहेनैव दीर्घं त्रिभुवनपदवीं लङ्घयन् यो लघिष्ठः पृष्ठे मेरोर्गरीयान् दलितमणिदृशत्विंशिरांसि विश्वस्योपरिष्टादपि च पुनरधस्तादिवास्ताद्रिमूर्ध्नि वृज्ञस्यावात्स एवं दुरधिगमपरिस्पन्दनस्यन्दनो वः धूर्तस्ताग्रग्रहाणि ध्वजपटपवनान्दोलितेन्दूनिदूरं राहोग्रासाभिलाषात् अनुसरति पुनर्दत्तचक्रव्यधाने शान्तश्वासासहेलाधुतविबुध ध्वनि निर्घरां भासि भद्रं देयासुर्वोदवीयो दिवि दिवसपते स्यन्दनप्रस्थितानि अक्षेरक्षां निवच्छ प्रतिसरवलयैर्योजयन्तो युगाग्रं धूस्तम्भे दग्धधूपा प्रहितसुमनसो गोचरे कूबरस्याच्चां चक्रे दधज्जो मलयजरजसा सिद्धवज्रश्रिसञ्झं वन्दन्ते यञ्जुमार्गे स नुदतु तुरितान्यंसु वत्स्यन्दनो वः उत्कीर्णस्वर्णरेणुद्रुतखुरिदलिता पार्श्वयो तस्य स्वैरभ्रान्तचक्रक्रमनिखिलमिल नेमि निम्नाभरेणा
मेरोर्मूर्धन्यघं वो विघटयतु रवेरेकवीहीरदस्या श्मोष्मोदस्ताम्बुरेक्ता प्रकटितपुलिनोद्धूसरा स्वध्वनि वा नत्तुं नाकालयानामनिसमुपैतां पद्धति पङ्क्तिरेवाक्षोदो नक्षत्ररासेरकुशलयमिळक्षक्रपिष्टस्य धूलिः शाह्रादो हरीणां सुरसिखरिधरी पूरयन्नेमिनादो यस्ताव्यात्तीव्रभानो स दिवि भुवि यथा व्यक्तचिह्नो रथो वः निस्पन्दानां विमानावलिविदित वितत दिवां देववृन्दारकाणां वृन्दैरानन्दसान्द्रोज्जममपि वहतां विन्दतां वन्दितुं नो मन्दाकिन्याममन्दः पुलिनभृतिमृदुर्मन्दिरे मन्दिराभे मन्दारैर्मण्डितारं दददरिदिनः कृस्यन्दनस्तान्मुदेवः चक्री चक्रारपङ्क्तिं हरिरपि च हरीन् दुर्जटिद्धूर्जदान्ता नक्षं नक्षत्रनादो ऋणभविवरुणकोबराग्रं कुबेरः रम्भः सङ्घः सुराणां जपदुपकृतये नित्ययुक्तस्य यस्य स्तौति प्रीतिप्रसन्नोन्वहमहिमरुचे स्तोवतात् सुन्दरो वः नेत्राहीनेन मूले विहितपरिकरसिद्धसाचेर्मरुद्धिः पादोपान्ते स्तुतोलं बलिहरिरपसाकर्षणाबद्धवेगः भ्राम्यन् व्योमाम्बुराशाव शिशिरकिरणश्चन्दनः सन्ततं वो दिस्या लक्ष्मीमतुल्यामतुलितमहिमे वापरो मन्दराद्रि यज्वायो बीजमह्नामपहततिमिरं चक्षुषामञ्जनं यद्वारं यन्मुक्तिभाजं यदखिल भुवनज्योतिषाम् एकमोकः यद्दृष्ट्यां भोरिधानं धरणिरससुधापान पात्रं महज्जातिस्याधीशस्य भाषां तदविकलमलं मङ्गलं मण्डलं वः वेलावर्धिष्णुसिन्धोपययोकमिताद् खमिवार्धोद्गताज्जग्रहोडु स्तोको भिन्नस्वजिह्नप्रसवमिव मधोरास्य मस्यन्मनांसि प्रातः पूष्णो शुभानि प्रशमयतु शिरशेखरीभूतमद्रे पौरस्त्यस्योद्भगवस्ति स्तिमिततमतमः खण्डनं मण्डलं वः प्रत्युक्तः सप्तहेमोज्ज्वलरुचिरजलः पद्मरागेण येन जायः किञ्जल्कपुञ्जो यदलिकुलसितेरम्बरे धीवरस्य कालव्याळस्य चिह्नं महिततममहोर्मूर्तिरत्तं महज्जा दीप्तांसो प्रातरव्यादविकलजगन्मण्डलं मण्डलं वः कस्त्रातारकाणां पततिरनु तनुरवस्याय बिन्दुर्यथेन्दु निद्राणादृक्स्मरारेरुरसि मुररिपो कौस्तुभो नोद्गवस्तिः वह्ने सापह्नवैव द्युतिरुदयगते यत्र तन्मण्डलं वो मार्ताण्डेयं पुनीता दिवि भुवि च तमां शिवमुष्णन्महांसि यत्प्राच्यां प्राच्यकास्ति प्रभवति च यतः प्राच्यसा उज्जिहानाम् इद्धं मध्ये यदह्नो भवति तत रुचा येन चोत्पाच्यते हः यत्पर्यायेण लोकात् प्रतपति च जगतां जीवितं यच्च तद्वो विश्वानुग्राहि विश्वं सृजदपि च रवेर्मण्डलं मुक्तयेस्तु शुष्यञ्चूढानुकारा मकरवततयो मारवीणां स्थलीनां योनोत्तप्ता स्फुटन्तो झटिति तिलतुलां याञ्चयेन्द्रायुगान्ते तच्चण्डासोरकाण्डत्रिभुवनदहना शङ्कया धामकृत्स्नं संसृत्यालोकमात्रं प्रलघुविदधतस्तान्मुदे मण्डलं वः उज्जज्जूज्जानवाप्यां बहुलततमः पङ्कपूरं विदार्य प्रोद्भिन्नं पत्रपार्श्वे शविरल वरुणच्छायया विस्फुरञ्च कल्याणानि क्रियद्वः कमलमिव महन्मण्डलं चण्डभानोरन्वितं तृप्तिहेतो रसकृदलिकुलाकारिणा राहुणा यतो चक्षुर्दक्षद्विषो यन्नतु दहति परं पूरयच्चेव कामं नास्तं जुष्टं मरुद्वी यदिहा नियमिनां यानपात्रं भवाब्दौ यद्वीतश्रान्तिशश्वद्भ्रमदपि जगतां भ्रान्तिमभ्रान्तिहन्ति भ्रत्नस्याख्या विरुद्ध क्रियमपि विहिता धायितन्मण्डलं वः सिद्धैः सिद्धान्तमिश्रं श्रितविधिविबुधैश्चारणैः चाटुगर्भं गीचा गन्धर्वमुख्यैर्मुहुरहिपति वीर्यातु धानैर्यतात्मा सार्धं साध्यैर्मुनीन्द्रैर्मुदितमतमनो मोक्षिभिः पक्षपातात्
प्रातः प्रारम्भमाणस्तुतिरवतुरभिविश्वगञ्जोदयो वः भासामासन्न भावादधिकतरपटोश्चक्रवालस्य तापा चेदागच्छिन्न गच्छत्तुरगपुरपुटन्यासनिस्यङ्कटङ्कैः निस्सङ्गस्यन्दनाङ्गभ्रमणनिकषणात् पातु वस्त्रिप्रकारं तत्तांसुस्तत्परीक्षा परैव परितः पर्यटन् हाटकाद्रिं नो शुष्कं नाकनज्जा विकसितकनकाम्भोरुहं भ्राजितं तो पृष्टा नैवोपभोग्या भवति भृशतरं नन्दनोज्जानलक्ष्मीः नो शृङ्गाणि निद्रुता तममर नो शृङ्गाणि धृतममरगिरे कालधौतानि धौतानि दन्धामज्जुमार्गे मृदयति दयया यत्र सोर्को वताद्वः ध्वान्तस्यैवान्तहेतुर्न भवति मलिनैकात्मनः पाप्मनोऽपि प्राक्पादोपान्तभाजां जनयति न परं पङ्कजानां प्रबोधं कत्तानि श्रेयसानाम् अपि न तु खलु यः केवलं वासराणां सौव्यादेकोज्जमेच्छा विहित बहु बृहद्विश्वकार्यो यमावः लोष्टाविचेष्टस्थितसेन तलो निःस्पृहीभूतदेहः सन्देहे प्राणितव्ये सपदि दश दिश प्रेक्षमाणोऽन्धकाराः निःश्वासायासनिष्टः परमपरवशो जायते जीवलोकः शोकेनेवान्यलोकानुदयकृति गते यत्र सोर्को वताद्वः क्रामन् लोलोऽपि लोकान् तदुपकृतिकृतावाश्रितस्थैर्यकोटिं नॄणां दृष्टिं विजिह्वां विदधपि करोत्यन्तरत्यन्त भद्रां यस्तापस्यापि हेतुर्भवति नियमनायकनिर्वाणदायी भूयात्सत्प्रागवस्थादधिकतरपरिणामोदयो अर्कश्रियैवः व्यापन्नर्तुर्न कालो व्यभिचरति फलं नौषधिर्व्युष्टिरिष्टा नेष्टे स्तृप्यन्ति देवा न हि वहति मरुन्निर्मलाभानि भानि आशाशान्तानभिञ्जं व्यवधि मुददयो बिभ्रति भूतक्ष्मां यस्मिन् त्रैलोक्यमेवं न चलति तपतिस्ताश्च सूर्यश्रियैवः कैलासे कृत्यवासा विहरति विरहत्रासदेहोढकान्तः श्रान्तस्येते महावधि जलधि विना छद्मना पद्मनाभः योगोद्योगैकतानो गमयति सकलं भासरस्वं स्वयंभू भ्रूरित्रैलोक्यचिन्ता भृतिभुवन विभो यत्र भास्वान् सवो व्याद् एतज्जन्मण्डलं खे तपति दिनकृतस्तारुचोर्चीषियानि द्योतन्ते तानि सामान्ययमपि पुरुषो मण्डलेणुर्यजूंषि एवं यं वेदत्रितयमयमयं वेदी समग्रो वर्गस्वर्गापवर्गो प्रकृतिरविकृतिः सोऽस्तु सूर्यश्रियैवः नाकोकः प्रत्यनीक क्षतिपटुमहसां वासवाग्रेण सा नाकोकः प्रत्यनीक क्षतिपटुमहसां वासवाग्रेसराणां सर्वेषां प्रसादुपातं जगति तमदिते रात्मजत्वे समेऽपि नाभित्याभिधानं निरतिशयगुणैरात्मनिन्यस्तमस्तु तृतीयस्त्रैलोक्यवन्दे स्थिदशमुनिगणैः स्तोस्तु सूर्यश्रियैवः भूमिं धाम्नोऽभिवृष्ट्या जगति जलमयीं पावनीं संस्कृताव व्याज्ञेयीं दाहशक्त्या मुहुरपि यजमानात्मिकां प्रार्थितार्थैलीनामाकाश एवामृतकरघटितां ध्वान्तपक्षस्वपर्व नेमं सूर्योष्टभेदां भव इवा भवतः प्रातोभिप्रश्यमूर्तिं प्राक्कालो निद्रपद्मनाकरपरिमळनाविर्भवत्पादशोभो भक्त्या त्यक्तोरुखेदो गतिदिविदिनता सूनुना नीयमानः सप्तास्वाप्तापरान्तान्यधिकमधुरयन्यो जगन्ति स्तुतोऽलं देवैदेवः सपायादपर इव मुरारातिरह्नां पतिर्वः यस्रष्टापां पुरस्तादचरवरः समभ्युन्नतिर्हेतुरेको लोकानां यस्त्रयाणां सितवोपरि परं दुर्विलङ्घ्येन विधाम्ना
सज्जे सिज्झेत् प्रसन्नज्युतिशुभचतुराशा मुखस्ताद्विभक्तो द्वेधा वेधाविवा इवा विष्कृतकमलरुचिः सोर्चिषा आकरो वहां सादृज्यूरीनदीसा दिशति दश दिशो दर्शयन् प्राग्भृतृशो यः सादृश्यं दृश्यते नो सदश शतदृशि त्रैदशे यस्य देशे दीप्तांशुर्वः सदिस्यादशिवयुगग दशादस्य तद्वादशात्मा शास्त्रस्यान् शर्म यस्याशय विदति शया दन्धसूकासनाज्जहा तीर्थानि व्यर्थकानि ह्रदनदसरसि निर्घरां भोजिनीनानोदन्वन्तोऽनुदन्ति प्रतिभयमसुखं स्वभ्रपातानुबन्धी आपो नाकापगाय अपि कलुषमुषो मज्जतां नैव यत्र त्रातुं यातेऽन्यलोकान् स दिशतु दिवसस्यैकहेतुर्हितं वहाय तत्पातालपङ्कप्लुतमिव तमसा चैकमुद्घाटमासीदप्रज्ञाता प्रतर्क्यं निरवगति तथा लक्षणं सुप्तमन्तः यादृक्कृष्टे कृष्टेः पुरस्तान्निसि निसि निखिलं जायते तागृदेवा त्रैलोक्यं यद्वियोगादवतुरभिरसौ सर्गतुल्योदयो वहा दीप्तेयोस्ताचलोऽस्मिन् भवति खलु स एवा परत्रोदयाद्रिर्यायामिन्युज्ज्वलेन्दु द्युतिरिह दिवसोऽन्यत्र तीव्रा तपः सः यद्वस्यो देशकाला विधिनियमयतो नोतु यं देशकाला यव्यात्सत्सप्रभुत्वा हितभुवनहितो हेतु न रह्नामिनो महा व्यग्रैरग्रग्रहोडुग्रसनगुरु भरेर्नो समग्रैरुदैग्रैः प्रत्यग्रैरीषदुग्रैरुदयगिरिगतो गोगणैर्गौरयन् गाम् उद्गाढार्चीर्विलीनां मरणगरनगग्राव गर्भामिवाह्नामग्रेयोऽग्रे विधत्ते ग्लपयतु गहनं सग्रहग्रामणीर्वहा योनिं साम्नां विधाता मधुरिपु रचितो दुर्जटिः शङ्करोऽसौ मृत्युः कालोलकाया पतिरपि धनतः पावको जातवेदा युद्धं संज्ञाडविद्धाति पदमृतभुजां या यदृच्छा प्रवृत्तास्तासामेवाभिधेयो अनुगतगुणगणैर्यः स सूर्योऽवताद्वः देवः किं बान्धवः स्यात् प्रिय सुहृदतवाचार्याहो स्विदर्यो रक्षाचक्षुर्न दीपो गुरुरतजनको जीवितं बीजमोजः एवं निन्नीयते यः किमिति न जगतां सर्वदा सर्वदोऽसौ सर्वाकारोपकारी दिशतु दशशताब्दीषु रभ्यद्दितं वहां फलश्रुति चत्वारिंशस्प्रभायास्त्र यमधज पुनर्वाजिनां षट्कमुक्तं पश्चानेतुर्द्विषट्कं पुनरपि च दशस्यन्दनस्यैकमुक्तं भूयोष्टौ मण्डलस्य स्फुटमथ च रवेर्विंशतिः श्रीमयूरे नेत्थं प्रातः पठेज्जः शतकमनुदिनं सूर्यसायुज्यमेति श्लोकान् लोकस्य भूचे शतमिति रचिता श्रीमयूरेण भक्त्या युक्तश्चैतान् पठेज्जः सकृदपि पुरुषः सर्वपापैर्विमुक्तः आरोग्यं सत्कवित्वं श्रियमतुलबलं कान्तिमायुप्रकर्षं विद्यामैश्वर्यवर्धं सुतमपि लभते सोऽत्र सूर्यप्रसादात् आरोग्यं सत्कवित्वं श्रियमतुलबलं कान्तिमायुप्रकर्षं विद्यामैश्वर्यवर्धं सुतमपि लभते सोऽत्र सूर्यप्रसादात् आरोग्यं सत्कवित्वं श्रियमतुलबलं कान्तिमायुप्रकर्षं विद्यामैश्वर्यवर्धं सुतमपि लभते सोऽत्र सूर्यप्रसादात्। ॐ श्री सूर्यनारायणाय